ध्यानम् वागीशायस्य वदन् लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदया संवित्तं नरसिंहं रूपमहं भजे देवताकार्यसिद्ध्यर्थं सभास्तम्भासमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां प्रदनायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रामालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि तये स्मरणात् सर्वपापाग्नं भक्तनाकद्राजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहपीडितानां भक्तानां प्रदनायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्त यज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये यायिदं पठते नित्यं ऋणविमोचनसंहितं श्रीनृसिंहम् अन्दृणीशाय तेजस् सत्यों धनं शीघ्रं वाम्युनाथ इति श्री ऋणविमोचन नरसिंहस्तोत्रं ध्यानम् संपूर्णम्।